நாராயண நாராயண நிமன்ாராயண நாராயண நாராயண நிமன்ாராயண நாராயண நாராயண பதவ நாராயண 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 பதவ நாராயண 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 நரநாராயண நாராயண நாராயண நரநாராயண நாராயண நாராயண ரிமன் நாராயண நாராயண நாராயண

अक्षर पद भ्रष्टम मात्राहीनं चयद्भवे सर्वम सम्यताम देव प्रसीद ररवे श्रीमद्भागवताय नमः पुराण पुरुषोत्तमाय नमः प्रार्थना पूर्वक नमस्कारं समर्पयामि भगवान ने प्रार्थना आजना दिवसनु करेलो पुण्य पूजन अर्चन कथा श्रवण वगैरे थी संचित થયेलो पुण्य हमारा समस्त पितृओ ने मुक्ति माटे हे परमात्मा तमने अर्पण

श्री द्वारिकाधीश दे। की जय समुंदा माता की जय माता की जय सद्गुरु देव की जय समस्त पितृ देव की जय श्रीमद् भागवत भगवान की ओम नमः पार्वती पते आरी जन्मनि वाङ्गवाय सर्वे तृप्तिमायान्तु मया गच्छ

पितृदेवताभ्यो नमः चन्दनमक्षतं पुष्पं समर्पया पूर्णादर्विपरापतसु पूर्णा पुनरापतौ अनेन पुरितं पात्रं वंशस्थपितृदेवतार्पणमस्तु श्रीकृष्णार्पण

सहस्रशिरेखा पुरुषः सहस्राक्षः सहस्रपापोमिनो सर्वात्स्वृतवार्यति जताङ्गुलं पुरुखये एवेदर्गुं सर्वं जलभूतं च भाव्यं मृदुश्येषानो जरङ्गेनातिरोहति एतावानश्य महिमातो जाया भूता श्रीवादश्रिया एवदो हृत्व उदेतपुरुषा पादोष्येः भवत् पुनः विद्वं जगरामत्सासनानसने अभितो जायत विराचोऽधिपुरुखः जातोतपूमिवधो पुरः समाजगनात् सर्वभूतः शम्भृतं ऋखदाज्यम् सकरे वाय विनार

मुखमादि माहुराय्याकृता कृता वैश्याद्या शूद्रो अजायत चन्द्रमा मनशोजापश्चक्षोः सूर्यो अजायत शूत्रा वायुष प्राणसमुखादग्निरजायत नाभ्या न्तरिक्षगो शिक्ष्णो योः समवर्तत श्रोतान् दधा लोका कल्पयुभाम पितृदेवताभ्यो नमः चन्दनं अक्षतानां च समर्पयामि ॐ वस्तम् शिवासुवासाः परिवेद आगात्सौ श्रेयान् भवति गायमानः नयन्ति मनसा मनसायन्तः श्रीमद्भागवताय नमः वस्त्रोपवस्त्रं समर्पयामि अधारार्तिक्यम् नमः इति मन्त्रेण सम्पूज्य Wow. Oh.